ओम श्री साईराम श्री गुरुभ्यो नमः। उत्तरं यत्समुद्रस्य हिमाद्रेश्चैव दक्षिणं वर्षं तद्भारतं नाम भारती यत्र सन्तति। विष्णुपुराणस्य एषः श्लोकः भारतदेशस्य वर्णनं करोति, परन्तु भारतदेशः इति केवलं पर्वतशिखराः, समुद्राः, सस्यराशिः एतेषां समाहारः नास्ति। सः प्रत्येकं भारतीयस्य चारित्र्यं, प्रेमभावः, त्यागः, भक्तिः, विचारः, संस्कृतिः, आचारः इत्येतेषां राष्ट्रभक्तानां धमनिषु या प्रवहति देशभक्तिः तस्याश्च आश्रयभूमिः। एतादृशस्य भव्यस्य अप्रमेयस्य भारतदेशस्य अमृतमहोत्सवं वयम् अद्य आचरन्तः स्मः। इदं दिनं केवलं ध्वजारोहणस्य वा मधुरवितरणस्य वा गीतागायनस्य वा दिनं नास्ति, परन्तु अनेक बलिदानानां, त्यागस्य उत्कृष्ट उदाहरणानां जनानां च पुनस्मरणं कृत्वा तद्वारा अस्माकं कृतज्ञतायाः, कर्तव्यानां च जागृतीकरणस्य दिनमस्ति। तस्मात् पूर्वम् अस्माकं भारतदेशस्य गतकालवैभवस्य विषये अस्माभिः किञ्चित् वा ज्ञातव्यमेव। वैज्ञानिक आविष्काराणां, तन्त्रज्ञानस्य च साहाय्येन वयम् इदानीं प्रगतिं प्राप्तवन्तः चेदपि एतेषां साहाय्येन विना एव अस्माकं प्राचीनदेशः विविधेषु विषयेषु विभिन्नरीत्या लोकप्रसिद्धिं प्राप्तः आसीत्। यथा भगवान् श्री सत्यसाई बाबा उक्तवन्तः, खण्ड खण्डान्तर ख्यातिनार्चिंचिन महनीयुలను కన్న मातृभूमि। या स्वेषु स्वेषु विषयेषु क्षेत्रेषु च असाधारणसाधकानाम्, अनेकेषां विज्ञानिनां, गणितज्ञानां, कवीनां, कलाविदां च जननी सा अस्माकं मातृभूमिः भारतम्। संगीतसाहित्यशास्त्रीयविद्यलंदु धीशक्ति चूपिन दिव्यभूमि। या दिव्यभूमिः संगीत साहित्य शास्त्रीय विद्यासु धीशक्तिं प्रदर्शितवती इयं भारतभूमिः। एतादृशः भव्यः विश्वगुरुः भारतदेशः परकीयानां नियन्त्रणे कथम् आगतम् इति पश्यामश्चेत् तत्र कारणभूतम् अस्मासु ऐक्यस्य अभावः, स्वार्थबुद्धिरेव। 200 वर्षाधिकं पारतन्त्र्यम् अनुभूय पुनः स्वातन्त्र्यं प्राप्तुं कीदृशं कष्टकार्पण्यम् अनुभूतम् इति अवर्णनीयम्। कोटि जनानां बलिदानस्य, निस्वार्थ भावस्य, प्रेमस्य फलमेव स्वातन्त्र्यं। तस्य स्मरणार्थमेव स्वातन्त्र्यदिनाचरणम्। प्राकृतिकरूपेण मनसः अधोगमनं सामान्यमेव। अद्य अस्माकं वस्तुस्थितिरपि एवमेव अस्ति। अतः पुनः देशप्रेमस्य उद्दीपनाय भारते इतिहासस्य त्यागबलिदानानां, सत्यदृष्टान्तानां च पुनस्स्मारणम् अत्यवश्यं वर्तते। श्री सत्यसाई बाबानां वाचि, पाश्चात्यवीरुल पारद्रोलिंचियो स्वातन्त्र्यमुनुगन्न समरभूमि। एषा समरभूमिः पाश्चात्यवीरान् रणाङ्गने मर्दयित्वा स्वातन्त्र्यभेरिं ननाद। अत्र एका लघुकथा। चन्द्रशेखर आजादः स्वातन्त्र्यनायकेषु अग्रगण्यः आसीत्। भगतसिंहस्य समकालीनः चेदपि आजादः कदापि समानस्तरस्य आराधनं न प्राप्नोत्। तथापि तस्य प्रयत्नाः, कर्माणि च न्यूनानि न आसन्। तस्य जीवनपर्यन्तम् एकमेव लक्ष्यमासीत् यत् आङ्ग्लजनानां कृते यथाशक्ति समस्या उत्पादनीया इति। तस्य प्रसिद्धा घोषणा, दुश्मन की गोलियों का सामना हम करेंगे, आजाद ही रहे हैं, आजाद ही रहेंगे, अस्य
अनुवादः अहं शत्रूणां गोलिकानां सम्मुखी भविष्यामि, अहं स्वतन्त्रः अभवम्, अहं सदा मुक्तः भविष्यामि इति। आज़ादस्य पूर्णनाम चन्द्रशेखर तिवारी आसीत्। एकस्मिन् पथसञ्चलने 16-वर्षीयः चन्द्रशेखरः आरक्षकैः गृहीतः बन्धितश्च। न्यायालये तस्य नाम, पितुर्नाम, निवासस्थानं च किमिति अपृच्छत्। तदा सः प्रत्युवाच यत् तस्य नाम आज़ादः, तस्य पितुः नाम स्वातन्त्रता, तस्य निवासस्थानं कारागारकोष्ठमस्ति इति। आज़ादः ब्रिटिश् जनानां कृते कीदृशम् उपद्रवं दत्तवान् इति तेषां प्रयत्नेन एव ज्ञायते। यथा यः आज़ादं जीवितं वा मृतं वा गृह्णाति तस्मै 30,000 रूप्यकाणां पुरस्कारः इति घोषमकुर्वन्। एतस्य अधिकमौल्यस्य कारणेन मोहिताः केचन जनाः आज़ादस्य निवासस्थानं ब्रिटिश् जनेभ्यः सूचितवन्तः। पूर्वसूचित आरक्षकाः उद्यानं परितः यदि जीवितुमिच्छसि तर्हि आत्मसमर्पणं करोतु इति उद्घोषितवन्तः। आज़ादः शौर्येण युद्धं कृत्वा 3 आरक्षकान् मारितवान्, परन्तु शीघ्रमेव स्वस्य बन्धूकशस्त्रे गोलिकानां न्यूनत्वं, उद्यानात् बहिः पलायितुम् अवकाशः नास्ति इति च ज्ञात्वा स्वबन्धूकशस्त्रतः स्वस्य शिरसि एव गोलिकां संस्थाप्य आत्मसमर्पणं कृतवान्। एवं दुश्मन के गोलियों का सामना हम करेंगे, आज़ाद ही रहे हैं और आज़ाद ही रहेंगे इति स्वव्रतं सः पालितवान्। स्वव्यक्तिगतं जीवनं सर्वस्वमपि देशस्य उन्नतये समर्प्य प्राप्यस्य स्वतन्त्रस्य रक्षणार्थं स्वसमर्पितवन्तः ये तेषां बहूनाम् उदाहरणं वयं द्रष्टुं शक्नुमः। कार्गिल् समये हृदयविद्रावकरीत्या मरणेन सह युद्ध्वा स्वस्य अप्रतिमदेशभक्तिं प्रकटितवन्तः विक्रम बात्रा, मनोज कुमार पांडे इत्यादयः। एतादृशाः वीरयोद्धारः अथवा वैज्ञानिक तन्त्रज्ञानक्षेत्रे काव्य साहित्यादि रूपेण वा देशस्य गरिमा प्रसारणकार्ये अत्यन्तं यशस्विनः अस्माकं अब्दुल कलाम, रवीन्द्रनाथ टागोर, जमशेदजी टाटा इत्यादयः देशभक्तेः मूर्तिरूपाः सर्वस्वमपि देशकार्यार्थं समर्प्य अनुसरणीयाः अभूवन्। अत्र सर्वसमर्पणाभावेन देशभक्ताः स्वस्य स्वस्य प्राणं, धनं सर्वं च भारतमातुः पदतले समर्पितवन्तः इति वयं पश्यामः। ईदृशं स्वातन्त्र्यम् अनुभूतवन्तः वयं धन्याः एव इति मनसि स्थापनीयम्। एतेन धन्यताभावेन सह उत्तरदायित्वमपि अस्माकं वर्तते। स्वस्य त्याग बलिदानद्वारा पारतन्त्र्यं निवार्य स्वातन्त्र्यं प्राप्तवन्तः जनाः सन्ति। तथा एव एतस्य स्वातन्त्र्यस्य संरक्षणाय स्वजीवनं समर्पितवन्तः जनाः अपि सन्ति। इदानीम् अस्माकं कर्तव्यं किम्? एतस्य संरक्षणम् उन्नतिरेव। पूर्वं यथोक्तम् अस्माकम् आन्तरिक ऐक्यस्य अभावः, स्वार्थपरता एव पारतन्त्रस्य कारणम्। एतस्मिन् विषये सैन्यद्वारा सीमाप्रदेशानां संरक्षणपूर्वकं बाह्यस्वातन्त्र्यसंरक्षणम् एका रीतिः, परन्तु एतदतिरिच्य भारतीयवैशिष्ट्यस्य अप्रतिमविचारस्य ज्ञानं प्राप्य एतस्य मूलभूतरूपस्य प्रारूपभूत आध्यात्मिकजीवनस्य च परिपालनं वर्धनं च अस्माकम् आद्यं कर्तव्यमस्ति। आधुनिक प्रपञ्चः विज्ञानादि सर्वेषु विषयेषु प्रतिक्षणं वर्धमानः अस्ति। अस्मिन् स्वार्थपूर्ण प्रपञ्चे वयं भारतीयाः कथं भिन्नाः इति चेत्
अस्माकं निस्वार्थभावेन संस्कृतिद्वारा एव। आधुनिकसमस्यानां न्यूनतानां च परिहारः अस्माकं भारतीय आध्यात्मिकतया सनातनधर्मेण इति न अतिशयोक्तिः। विश्वभ्रातृत्वं, प्रेमभावः, दैवभक्तिः, पापभीरुत्वं, सर्वे जनाः सुखिनो भवन्तु इत्यादि उन्नतगुणानां प्रसारणे कारणीभूतः एकधर्मः अस्माकं सनातनधर्मः। अतः सनातनधर्मस्य परिपालनं स्वस्य जीवने कृत्वा यावत् शक्यम् अन्यानपि संयोज्य प्राप्तं स्वातन्त्र्यं सुभद्ररीत्या संरक्ष्य अस्माकं कर्तव्यं पालयामः। भारतमातुः सुपुत्राः भूत्वा तस्याः सेवां सदा कुर्मः इत्युक्त्वा पुनः भव्य भारत स्वातन्त्र्य अमृतमहोत्सवस्य शुभाशयं वितीर्य विरमामः।